स्थापयामि पूजयामि। ओम इंद्रं विश्वरत्तरिवामहे जनेभ्यः अस्माकमस्तु देवतः अग्निं गोगौरुणीमहे भूतानं विश्ववेदम् अस्य यज्ञस्य सकृतं यमायजो मगन्दुरुत यमायुधाय मगमयज्ञो गच्छत्यग्निदोषवरं कृतः मोचनपरापरानिरतिगृहणामदे अधीष्टदुष्टया धनः इमं मे वर्णश्रुतिया मज्जाजमुदया त्वामवस्वराजगे अवगाय रुदत्पदे दत्तोर्धामादरद्भुज अवांशौर्णीमहे होमो धेनवंशो मार्वन्तमाधुकम् होमो वीरङ्गिरपुण्यं ददातु राधन्यं विदद्यगो विदेयं विदुःश्रवणं योदराधमस्मै तमेजानं जगदद्युत्ययं धियन्तिन्नो देहो मेवयं पूषाणाधारधामदक्षिणावायुरद्वत्सय गोनामृते भवानुक्षराये धने यच्छान सर्वसप्रदाः अस्मिन् कलशे विक्रान्तस्तविपालकमावाहयामि स्थापयामि पूजयामि हरश्री वरसिद्धिविनायकस्वामिने नमः। मन में गणपति भगवान ध्यान ओम ध्यायेत् गजाननं भूतगणादिसेवितकवित्तजम्बूफलचारभक्षणम् उमासुतं शोकविनाशकारणमामि विघ्नेश्वरपादपङ्कजम् भवसञ्चितबाहुकविध्वंसनविचक्षणम् विघ्नान्धकारभास्वन्दं विघ्नराजमहं भजे एकदन्तं शूर्पकर्णं गजवक्त्रं चतुर्भुजम् आशान्तुचतरं देवं ध्यायेत् सिद्धिविनायकम्। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते कुलम्बोधराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः।